देवौ हे देवाः। इकारान्तः पुल्लिङ्गः हरिशब्दः। हरिः हरी हरयः हरिं हरी हरीन् हरिणा हरिभ्यां हरिभिः हरये हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः हरेः हरयोः हरीणां हरौ हरयोः हरिषु हे हरे हे हरी हे हरयः। इकारान्तः पुल्लिङ्गः पति शब्दः। पतिः पती पतयः पतिं पती पतीन् पत्या पतिभ्यां पतिभिः पत्ये पतिभ्यां पतिभ्यः पत्युः पतिभ्यां पतिभ्यः पत्युः पत्योः पतीनां पत्यौ पत्योः पतिषु हे पते हे पती हे पतयः। उकारान्तः पुल्लिङ्गः गुरु शब्दः। गुरुः गुरू गुरवः गुरुं गुरु गुरून् गुरुणा गुरुभ्यां गुरुभिः गुरवे गुरुभ्यां गुरुभ्यः गुरोः गुरुभ्यां गुरुभ्यः गुरोः गुर्वोः गुरूणां गुरौ गुर्वोः गुरुषु हे गुरो हे गुरु हे गुरवः। ऋकारान्तः पुल्लिङ्गः पितृशब्दः। पिता पितरौ पितरः पितरं पितरौ पितॄन् पित्रा पितृभ्यां पितृभिः पित्रे पितृभ्यां पितृभ्यः पितुः पितृभ्यां पितृभ्यः पितुः पित्रोः पितॄणां पितरि पित्रोः पितृषु हे पितः हे पितरौ हे पितरः। कर्ता कर्तारौ कर्तारः कर्तारं कर्तारौ कर्तॄन् कर्त्रा कर्तृभ्यां कर्तृभिः कर्त्रे कर्तृभ्यां कर्तृभ्यः कर्तुः कर्तृभ्यां कर्तृभ्यः कर्तुः कर्त्रोः कर्तॄणां कर्तरि कर्त्रोः कर्तृषु हे कर्तः हे कर्तारौ हे कर्तारः। उकारान्तः पुल्लिङ्गः आत्मभू शब्दः। आत्मभुः आत्मभुवौ आत्मभुवः आत्मभुवम् आत्मभुवौ आत्मभुवः आत्मभुवा आत्मभूभ्यां आत्मभूभिः आत्मभुवे आत्मभूभ्यां आत्मभूभ्यः आत्मभुवः आत्मभूभ्यां आत्मभूभ्यः आत्मभुवः आत्मभुवोः आत्मभुवाम् आत्मभुवि आत्मभुवोः आत्मभूषु हे आत्मभुः हे आत्मभुवौ हे आत्मभुवः। उकारान्तः पुल्लिङ्गः गो शब्दः। गौः गावौ गावः गां गावौ
ग, गवा, गोभ्याम, गोभिः, गवे, गोभ्याम, गोभ्यः, गोः, गोभ्याम, गोभ्यः, गोः, गवोः, गवाम, गवी, गवोः, गोषु, हे गौः, हे गावौ, हे गावः। नकारान्तः पुल्लिङ्गः महिमन् शब्दः। महिमा, महिमानौ, महिमानः, महिमानं, महिमानौ, महिम्नः, महिम्ना, महिमभ्यां, महिमभिः, महिम्ने, महिमभ्यां, महिमभ्यः, महिम्नः, महिमभ्यां, महिमभ्यः, महिम्नः, महिम्नोः, महिम्नां, महिम्नि, महिमनि, महिम्नोः, महिमसु, हे महिमन्, हे महिमानौ, हे महिमानः। नकारान्तः पुल्लिङ्गः राजन् शब्दः। राजा, राजानौ, राजानः, राजानं, राजानौ, राज्ञः, राज्ञा, राजभ्यां, राजभिः, राज्ञे, राजभ्यां, राजभ्यः, राज्ञः, राजभ्यां, राजभ्यः, राज्ञः, राज्ञोः, राज्ञां, राज्ञी, राजनी, राज्ञोः, राजसु, हे राजन्, हे राजानौ, हे राजानः। नकारान्तः पुल्लिङ्गः ब्रह्मन् शब्दः। ब्रह्मा, ब्रह्माणौ, ब्रह्माणः, ब्रह्माणं, ब्रह्माणौ, ब्रह्मणः, ब्रह्मणा, ब्रह्मभ्यां, ब्रह्मभिः, ब्रह्मणे, ब्रह्मभ्यां, ब्रह्मभ्यः, ब्रह्मणः, ब्रह्मभ्यां, ब्रह्मभ्यः, ब्रह्मणः, ब्रह्मणोः, ब्रह्मणां, ब्रह्मणि, ब्रह्मणोः, ब्रह्मसु, हे ब्रह्मन्, हे ब्रह्माणौ, हे ब्रह्माणः। इन्नन्तः पुल्लिङ्गः गुणिन् शब्दः। गुणी, गुणिनौ, गुणिनः, गुणिनं, गुणिनौ, गुणिनः, गुणिना, गुणिभ्यां, गुणिभिः, गुणिने, गुणिभ्यां, गुणिभ्यः, गुणिनः, गुणिभ्यां, गुणिभ्यः, गुणिनः, गुणिनोः, गुणिनां, गुणिनि, गुणिनोः, गुणिषु, हे गुणिन्, हे गुणिनौ, हे गुणिनः। सकारान्तः पुल्लिङ्गः विद्वस् शब्दः। विद्वान्, विद्वांसौ, विद्वांसः, विद्वांसं, विद्वांसौ, विदुषः, विदुषा, विद्वद्भ्यां, विद्वद्भिः, विदुषे, विद्वद्भ्यां, विद्वद्भ्यः, विदुषः, विद्वद्भ्यां, विद्वद्भ्यः, विदुषः, विदुषोः, विदुषां, विदुषी, विदुषोः, विद्वत्सु, हे विद्वन्, हे विद्वांसौ, हे विद्वांसः। सकारान्तः पुल्लिङ्गः चन्द्रमस् शब्दः। चन्द्रमा, चन्द्रमसौ, चन्द्रमसः, चन्द्रमसं,
चंद्रमसौ चंद्रमसः चंद्रमसा चंद्रमोभ्याम चंद्रमोभिः चंद्रमसे चंद्रमोभ्याम चंद्रमोभ्यः चंद्रमसः चंद्रमोभ्याम चंद्रमोभ्यः चंद्रमसः चंद्रमसोः चंद्रमसाम चंद्रमसि चंद्रमसोः चंद्रमस्सु। हे चंद्रमः हे चंद्रमसौ हे चंद्रमसः। अकारान्तः स्त्रीलिंगः रमा शब्द। रमा रमे रमाः रमां रमे रमाः रमया रमाभ्यां रमाभिः रमायै रमाभ्यां रमाभ्यः रमायाः रमाभ्यां रमाभ्यः रमायाः रमयोः रमाणां रमायां रमयोः रमासु। हे रमे हे रमे हे रमाः। इकारान्तः स्त्रीलिंगः मति शब्दः। मतिः मती मतयः मतिं मती मतीः मत्या मतिभ्यां मतिभिः मत्यै मतये मतिभ्यां मतिभ्यः मत्याः मतेः मतिभ्यां मतिभ्यः मत्याः मतेः मत्योः मतीनां मत्यां मतौ मत्योः मतीषु। हे मते हे मती हे मतयः। ऊकारान्तः स्त्रीलिंगः धेनु शब्दः। धेनु धेनु धेनवः धेनुं धेनु धेनूः धेन्वा धेनुभ्यां धेनुभिः धेन्वै धेनवे धेनुभ्यां धेनुभ्यः धेन्वाः धेनोः धेनुभ्यां धेनुभ्यः धेन्वाः धेनोः धेन्वोः धेनूनां धेन्वां धेनौ धेन्वोः धेनुषु। हे धेनु हे धेनु हे धेनवः। इकारान्तः स्त्रीलिंगः नदी शब्दः। नदी नद्यौ नद्यः नदीं नद्यौ नदीः नद्या नदीभ्यां नदीभिः नद्यौ नदीभ्यां नदीभ्यः नद्याः नदीभ्यां नदीभ्यः नद्याः नद्योः नदीनां नद्यां नद्योः नदीषु। हे नदी हे नद्यौ हे नद्यः। ईकारान्तः स्त्रीलिंगः स्त्री शब्दः। स्त्री स्त्रियौ स्त्रियः स्त्रियं स्त्रीं स्त्रियौ स्त्रियः स्त्रीः स्त्रिया स्त्रीभ्यां स्त्रीभिः स्त्रियै स्त्रीभ्यां स्त्रीभ्यः स्त्रियाः स्त्रीभ्यां स्त्रीभ्यः स्त्रियाः स्त्रियोः स्त्रीणां स्त्रियां स्त्रियोः स्त्रीषु। हे स्त्री हे स्त्रियौ हे स्त्रियः। ईकारान्तः स्त्रीलिंगः श्री शब्दः। श्रीः श्रियौ श्रियः श्रियं श्रियौ श्रियः श्रिया श्रीभ्यां
श्रीभिः श्रियै श्रिये श्रीभ्यां श्रीभ्यः श्रियाः श्रियः श्रीभ्यां श्रीभ्यः श्रियाः श्रियः श्रियोः श्रीणां श्रियां श्रियां श्रीई श्रियोः श्रीषु हे श्रीः हे श्रियौ हे श्रियः। अकारान्तः नपुंसकलिङ्गः फलशब्दः फलं फले फलानि फलं फले फलानि फलेन फलाभ्यां फलैः फलाय फलाभ्यां फलेभ्यः फलात् फलाद् फलाभ्यां फलेभ्यः फलस्य फलयोः फलानां फले फलयोः फलेषु हे फल हे फले हे फलानि। ईकारान्तः नपुंसकलिङ्गः वारी शब्दः वारी वारिणी वारीणि वारी वारिणी वारीणि वारिणा वारिभ्यां वारिभिः वारिणे वारिभ्यां वारिभ्यः वारिणः वारिभ्यां वारिभ्यः वारिणः वारिणोः वारीणां वारिणि वारिणोः वारिषु हे वारे हे वारी हे वारिणि हे वारीणि। इकारान्तः नपुंसकलिङ्गः दधि शब्दः दधि दधिनी दधीनि दधि दधिनी दधीनि दधना दधिभ्यां दधिभिः दधने दधिभ्यां दधिभ्यः दधनः दधिभ्यां दधिभ्यः दधनः दधनोः दधनां दधनी दधिनी दधनोः दधिषु हे दधे हे दधि हे दधिनी हे दधीनि। उकारान्तः नपुंसकलिङ्गः मधु शब्दः मधु मधुनी मधूनि मधु मधुनी मधूनि मधुना मधुभ्यां मधुभिः मधुने मधुभ्यां मधुभ्यः मधुनः मधुभ्यां मधुभ्यः मधुनः मधुनोः मधूनां मधुनि मधुनोः मधुषु हे मधु हे मधु हे मधुनी हे मधूनि। अकारान्तः पुल्लिङ्गः सर्वनाम सर्वशब्दः सर्वः सर्वौ सर्वे सर्वं सर्वौ सर्वान् सर्वेण सर्वाभ्यां सर्वैः सर्वस्मै सर्वाभ्यां सर्वेभ्यः सर्वस्मात् सर्वाभ्यां सर्वेभ्यः सर्वस्य सर्वयोः सर्वेषां सर्वस्मिन् सर्वयोः सर्वेषु। अकारान्तः पुल्लिङ्गः सर्वनाम पूर्वशब्दः पूर्वः पूर्वौ पूर्वे पूर्वाः पूर्वं पूर्वौ पूर्वान् पूर्वेण पूर्वाभ्यां पूर्वैः पूर्वस्मै पूर्वाभ्यां पूर्वेभ्यः पूर्वस्मात् पूर्वस्माद् पूर्वात् पूर्वाद्
पूर्वाभ्यां पूर्वेभ्यः पूर्वस्य पूर्वयोः पूर्वेषां पूर्वस्मिन् पूर्वे पूर्वयोः पूर्वेषु। अकारान्तः स्त्रीलिङ्गः सर्वनाम सर्वा शब्दः। सर्वा सर्वे सर्वाः सर्वां सर्वे सर्वाः सर्वया सर्वाभ्यां सर्वाभिः सर्वस्यै सर्वाभ्यां सर्वाभ्यः सर्वस्याः सर्वाभ्यां सर्वाभ्यः सर्वस्याः सर्वयोः सर्वासां सर्वस्यां सर्वयोः सर्वासु। मकारान्तः पुल्लिङ्गः सर्वनाम किं शब्दः। कः कौ के कम कौ कान् केन काभ्यां कैः कस्मै काभ्यां केभ्यः कस्मात् कस्माद् काभ्यां केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु। मकारान्तः स्त्रीलिङ्गः सर्वनाम किं शब्दः। का के काः कां के काः कया काभ्यां काभिः कस्यै काभ्यां काभ्यः कस्याः काभ्यां काभ्यः कस्याः कयोः कासां कस्यां कयोः कासु। मकारान्तः नपुंसकलिङ्गः सर्वनाम किं शब्दः। किं के कानि किं के कानि केन काभ्यां कैः कस्मै काभ्यां केभ्यः कस्मात् कस्माद् काभ्यां केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु। मकारान्तः पुल्लिङ्गः सर्वनाम इदं शब्दः। अयं इमौ इमे इमं इमौ इमान् अनेन आभ्यां एभिः अस्मै आभ्यां एभ्यः अस्माद् आभ्यां एभ्यः अस्य अनयोः येषाम् अस्मिन् अनयोः येषु। मकारान्तः स्त्रीलिङ्गः सर्वनाम इदं शब्दः। इयम् इमे इमाः इमां इमे इमाः अनया आभ्यां आभिः अस्यै आभ्यां आभ्यः अस्याः आभ्यां आभ्यः अस्याः अनयोः आसाम् अस्याम् अनयोः आसु। मकारान्तः नपुंसकलिङ्गः सर्वनाम इदं शब्दः। इदम् इमे इमानि इदम् इमे इमानि अनेन आभ्यां एभिः अस्मै आभ्यां एभ्यः अस्मात् आभ्यां एभ्यः अस्य अनयोः येषाम् अस्मिन् अनयोः येषु। दकारान्तः पुल्लिङ्गः सर्वनाम तद् शब्दः। सः तौ ते तं तौ तान् तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु। दकारान्तः स्त्रीलिङ्गः सर्वनाम तद् शब्दः। सा ते ताः तां ते ताः
तया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः तयोः तासां तस्यां तयोः तासु तत् ते तानि तत् ते तानि तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु दकारान्तः पुल्लिंगः सर्वनाम एतद् शब्द एषः एतौ एते एतम् एतौ एतान् एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतस्मात् एताभ्याम् एतेभ्यः एतस्य एतयोः एतेषाम् एतस्मिन् एतयोः एतेषु दकारान्तः स्त्रीलिंगः सर्वनाम एतत् शब्दः एषा एते एताः एताम् एते एताः एतया एताभ्याम् एताभिः एतस्यै एताभ्याम् एताभ्यः एतस्याः एताभ्याम् एताभ्यः एतस्याः एतयोः एतासाम् एतस्याम् एतयोः एतासु दकारान्तः नपुंसकलिंग सर्वनाम एतद् शब्दः एतत् एते एतानि एतत् एते एतानि एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतस्मात् एताभ्याम् एतेभ्यः एतस्य एतयोः एतेषाम् एतस्मिन् एतयोः एतेषु दकारान्त स्त्रीलिंगः सर्वनाम अस्मद् शब्द अहम् आवाम वयम् माम आवाम अस्मान् मया आवाभ्याम् अस्माभिः मह्यम् आवाभ्याम् अस्मभ्यम् मत् आवाभ्याम् अस्मत् मम आवयोः अस्माकं मयि आवयोः अस्मासु दकारान्त स्त्रीलिंगः सर्वनाम युष्मद् शब्दः त्वं युवाम यूयम् त्वाम त्वा युवाम वाम युष्मान् वः त्वया युवाभ्यां युष्माभिः तुभ्यं ते युवाभ्यां वाम युष्मभ्यं वः त्वत् त्वद् युवाभ्यां युष्मत् युष्मद् तव ते युवयोः वाम युष्माकं वः त्वयि युवयोः युष्मासु तकारान्तः पुल्लिंगः सर्वनाम भवत् शब्दः भवान् भवन्तौ भवन्तः भवन्तं भवन्तौ भवतः भवता भवद्भ्यां भवद्भिः भवते भवद्भ्यां भवद्भ्यः भवतः भवद्भ्यां भवद्भ्यः भवतः भवतोः भवतां भवती भवतोः भवत्सु एवमेव भगवत् गतवत् श्रुतवत् इत्यादीनां पुल्लिंगानां शब्दानाम् अपि रूपाणि भवन्ति. The vibhaktis finishes here. Then one dhatu. Dhatu rupani bhusatayam lat lakara. प्रथम पुरुषः एकवचनं भवति प्रथम पुरुषः द्विवचनं भवतः
प्रथम पुरुषः बहुवचनं भवन्ति, मध्यम पुरुषः एकवचनं भवसि, मध्यम पुरुषः द्विवचनं भवथः, मध्यम पुरुषः बहुवचनं भवथ, उत्तम पुरुषः एकवचनं भवामि, उत्तम पुरुषः द्विवचनं भवावः, उत्तम पुरुषः बहुवचनं भवामः। सो भवति, भवतः, भवन्ति, भवसि, भवथः, भवथ, भवामि, भवावः, भवामः। लोट लकार भवतु, भवतात्, भवतां, भवन्तु, भव, भवतात्, भवतं, भवत, भवानी, भवाव, भवाम। लंग लकार अभवत्, अभवताम, अभवन्, अभवः, अभवतम, अभवत, अभवम, अभवाव, अभवाम। विधिलिंग लकार भवेत्, भवेताम, भवेयुः, भवेः, भवेतम, भवेत, भवेयम, भवेव, भवेम। लृट् लकार भविष्यति, भविष्यतः, भविष्यन्ति, भविष्यसि, भविष्यतः, भविष्यथ, भविष्यामि, भविष्यावः, भविष्याम। लृङ् लकार अभविष्यत्, अभविष्यताम्, अभविष्यन्, अभविष्यः, अभविष्यतम्, अभविष्यत, अभविष्यम्, अभविष्याव, अभविष्याम। अस् भुवि लट् लकार अस्ति, स्तः, सन्ति, असि, स्थः, स्थ, अस्मि, स्वः, स्मः। लोट लकार अस्तु, स्तात्, स्ताम्, सन्तु, एधि, स्तात्, स्तम्, स्त, असानि, असाव, असाम। लंग लकार आसीत्, आस्ताम्, आसन्, आसीः, आस्तम्, आस्त, आसम्, आस्व, आस्म। विधिलिंग लकार स्यात्, स्याताम्, स्युः, स्याः, स्यातम्, स्यात, स्याम्, स्याव, स्याम। डुक्री करणे करोति, कुरुतः, कुर्वन्ति, करोषि, कुरुतः, कुरुथ, करोमि, कुर्वः, कुर्मः। लोट लकार करोतु, कुरुतात्, कुरुताम्, कुर्वन्तु, कुरु, कुरुतात्, कुरुतम्, कुरुत, करवाणि, करवाव, करवाम। लंग लकार अकरोत्, अकुरुताम्, अकुर्वन्, अकरोः, अकुरुतम्, अकुरुत, अकरोः, अकुरुतम्, अकुरुत, अकरवम्, अपूर्व, अकूर्म। विधिलिंग लकार कुर्यात्, कुर्याताम्, कुर्युः, कुर्याः, कुर्यातम्, कुर्यात, कुर्याम्, कुर्याव, कुर्याम। लृट् लकार करिष्यति, करिष्यतः, करिष्यन्ति, करिष्यसि, करिष्यथः, करिष्यथ, करिष्यामि, करिष्यावः, करिष्यामः। लृङ् लकार आकरिष्यत्, आकरिष्यताम्, आकरिष्यन्, आकरिष्यः, आकरिष्यतम्, आकरिष्यत, आकरिष्यम्, आकरिष्याव, आकरिष्याम। Hare Krishna. So practice at home. Okay, we'll meet again tomorrow. Hare Krishna, Prabhu. Hare Krishna.